अथ मङ्गलकवचम्। ॐ श्रीगणेशाय नमः। अस्य श्री अङ्गकारककवचस्तोत्रस्य मन्त्रस्य काश्यपऋषिः अनुष्टुप्छन्दः। अङ्गारको देवता भौमपित्यर्थं जपे विनियोगः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारद वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा। सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः। यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम्। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारद वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा। सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः। यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम्। सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं। रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ मङ्गलकवचम्। ॐ श्रीगणेशाय नमः। अस्य श्री अङ्गकारककवचस्तोत्रस्य मन्त्रस्य काश्यपऋषिः अनुष्टुप्छन्दः। अङ्गारको देवता भौमपित्यर्थं जपे विनियोगः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारद वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा।
सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः। यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारदवरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा। सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः। यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ मङ्गलकवचम्। ॐ श्रीगणेशाय नमः। अस्य श्री अङ्गकारककवचस्तोत्रस्य मन्त्रस्य काश्यपऋषिः अनुष्टुप्छन्दः। अङ्गारको देवता भौम्पित्यर्थं जपे विनियोगः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारदवरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा। सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः। यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारदवरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः।
कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। अथ मङ्गलकवचम्। ॐ श्रीगणेशाय नमः। अस्य श्री अङ्गकारककवचस्तोत्रस्य मन्त्रस्य काश्यपऋषिः अनुष्टुप्छन्दः अङ्गारको देवता भौम्पित्यर्थं जपे विनियोगः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारदवरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मे सगमो गदाभृत् धारासुतः शक्तिधरस्य शूली सदा मम वारदवरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं मे धरणीसुतः श्रयो रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजो मे रक्तमाली च हस्तो शक्तिधरेस्तथा वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः जानुजङ्घे कुजः पातु पादो भक्तप्रियः सदा सर्वाण्ययानि चाङ्गानि रक्षन् मे सवाहनः यम इदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदम् सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। इति श्रीमार्कण्डेयपुराणे मङ्गलकवचम्।